दीपस्त्वमेव जगतां दैतारुचिस्ते दीर्घं तमप्रतिनिवर्त्यमिदं युवाभ्यां स्तव्यं स्तवप्रियतमः शरणोक्तिवश्यं स्तोतुः भवन्तमभिलष्यति जन्तुरेशः दीपं पापहरोनॄणां दीपापन्निवारकः दीपो विदन्ति सुकृतं दीपसम्प्रदायकः देवानाम् तुष्टिदो दीपं, दीपं पितॄणाम् प्रीतिदायकं दीपञ्ज्योतिपरब्रह्मा दीपञ्ज्योतिजनार्दना दीपो हरति मे पापं नमोस्तुते शुभं कुरुष्वं कल्याणम् आरोग्यं सुखसम्पदं मम बुद्धिप्रकाशं च दीपज्योतिनमोऽस्तुते या स्त्रीपतिव्रता लोके ಗೃಹಂ ದೀಪೈಸ್ತು ಪೂಜೆಯೇ ದೀಪಂ ಪ್ರದಕ್ಷಿಣಾ ಮಂಗಳಂ ಇತಿ ಮಂಗಳೀಪಲಕ್ಷ್ಮೀ ಸ್ತೋತ್ರ ಸಂಪೂರ್ಣ ದೀಪಲಕ್ಷ್ಮೀ ಸ್ತೋತ್ರ ನಿಮಗೆಲ್ಲ ಇಷ್ಟ ಆದ ಪಕ್ಷದಲ್ಲಿ ಒಂದು ಲೈಕ್ ಮಾಡಿ ಹಾಗೆ ಈ ಚಾನಲ್ನ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡೋದನ್ನು ಮರೆಯಬೇಡಿ ಧನ್ಯವಾದಗಳು